प्रारम्भं कुर्मः वा? अद्य पुनः धनञ्जय पाण्डेयः आगतः अस्ति। अहं ह्यः उक्तवान् आसम् सः सम्यक् कृत्वा पुनः सरस्वती वन्दनां कुर्यात्। यदि सः सन्नद्धः स्यात् तर्हि करिष्यति, अन्यथा कोऽपि अन्यः करिष्यति। आं महोदय। करिष्यति भवान्? आमाम्। आं महोदय, कुर्वन्तु धनञ्जय पाण्डे महोदय। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं पशुमृगवरा एतिहस्तं प्रसन्नं पद्मासीनं समन्तासतुत्ममर्गणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरम् पंचवक्त्रं त्रिनेत्रं शोभनं सम्यक् आसीत्। आम्। परन्तु अहं तु उक्तवान् आसम् यत् सरस्वती वन्दना या कृता आसीत् ह्यः सा एव वन्दना पुनः भवतु कस्मिन्नपि दिवसे पुनः करिष्यति भवान्। अधुना अद्य यत् आसीत् तत् सम्यक् आसीत्। आम्, इतः परम् अहम् अद्यतनीं कक्षां स्वीकर्तुम् अहं महोदयं सादरं निवेदयामि महोदयः। अधुना तु केवलं 14 जनाः एव सन्ति। भवतु, आरम्भः भवेत्, जनाः शनैः शनैः आगमिष्यन्ति। आं महोदय। तर्हि विषयः आसीत् पताकास्थानकम्। पताकास्थानकविषये विवेचनं जायमानम् आसीत्। यद्यपि अत्र पताकास्थानकस्य आवश्यकता नासीत् विवेचनस्य, परन्तु स्वयं धनञ्जयः कथयति यत् पताका इति शब्दः आगतः, अत एव पताकास्थानकमपि एकं तत्त्वं भवति, अत एव पताकास्थानकस्य विवेचनं करोमि। यद्यपि पताकास्थानकस्य विवेचनम् अन्यत्र करणीयम् आसीत्, यतोहि पताकास्थानकं यद् भवति तत् सूच्यकथा वस्तुवत् भवति। अहम् उक्तवान् आसम् यत् अभिनयदृष्ट्या वाच्यं सूच्यं च कथावस्तु भवति। तर्हि सूच्यकथा वस्तुनः कृते अर्थोपक्षेपकानां विवेचनं जायते, परन्तु अर्थोपक्षेपकातिरिक्तमपि अनेके अन्ये विषयाः भवन्ति यान् वयं सूच्यं वस्तु वक्तुं शक्नुमः। यदा एतस्मिन् विषये विचारः भविष्यति तदा अहम् एतस्मिन् विषये विस्तरेण कथयिष्यामि। तर्हि पताकास्थानकस्य विवेचनम् अग्रे करणीयमासीत् इति धनञ्जयः स्वयमपि स्वीकरोति, परन्तु अत्र उक्तवान् अस्ति यत् पताका शब्दस्य उल्लेखः जातः, अत एव तद्वारा पताकास्थानकं किं भवति अस्यापि विवेचनम् अहं करोमि। अत एव पताकास्थानकस्य विवेचनं कृतवान् अस्ति। पताकास्थानकं भवति वस्तुतः नाट्ये तु नाट्यत्वं भवति। अत एव तु उक्तमस्ति यत् काव्येषु नाटकं रम्यं कथं भवति, रमणीयं कथं भवति, यतोहि तत्र किञ्चित् विशिष्टम् आगच्छति। वस्तुतः नाटकेषु द्वन्द्वस्य विशेषरूपेण विवरणं भवति। काव्यस्य विधाः सन्ति, विधाः। तर्हि काव्यविधासु नाट्यम् एतादृशी विधा भवति यत्र
काचित् रमणीयता आगच्छेत् विशेषतया। अतएव तत्र द्वन्द्वस्य प्रयोगः भवति। पाश्चात्य नाट्यशास्त्र विवेचने अपि नाट्यशास्त्रकाराः कथयन्ति यत् नाटके यथा द्वन्द्वस्य विवेचनं भवति तथा तन्नाटकम् अधिकम् उत्कृष्टं भवति। द्वन्द्वस्य अर्थात् पक्षद्वयस्य विवेचनं भवेत्। भिन्नः विषयः अस्ति। तर्हि अत्र पताकास्थानकं किं भवति? भवति किं यत् कोऽपि अभिनेता अथवा कोऽपि किमपि चरित्रं यद् भवति तत् किमपि वाक्यं कथयति, परन्तु तस्य वाक्यस्य अभिप्रायः भिन्नः अपि जायते। अथवा अन्यः कोऽपि यः जनः भवति तत्र रङ्गमञ्चोपरि, सः तस्य वाक्यस्य भिन्नतया अर्थं कृत्वा किञ्चित् वदति, तस्य व्याख्या अग्रे गत्वा मिलति। अतएव पताकास्थानकं पताकावत्, यथा पताका आकाशे वियति प्रतरति, तथैव पताकास्थानकमपि अग्रे गत्वा स्वकीयं तत्त्वं विस्तारयति। इदं पताकास्थानकं भवति। मम वस्तुतः शोधकार्यं विशेषरूपेण अस्ति उत्तराराक्षसे। उत्तराराक्षसनाटकविषये प्रायः सर्वे जानन्ति। तत्र या कथावस्तु अस्ति सा अतीव संश्लिष्टा अस्ति। सामान्यरूपेण तस्य कथानकं जनाः जानन्ति। अहं कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयतः विद्यावारिधिं कृतवान् PhD इत्यस्य। मम शोधप्रबन्धः संस्कृते अस्ति, परन्तु प्रकाशकाः संस्कृतेन प्रकाशनार्थं सहमताः न अभवन्। अतएव हिंदी भाषया पुनः अहं कृतवान् आसम्। तस्य इदं मम पुस्तकम् अस्ति उत्तराराक्षस परिशीलनम् इति। अत्र मया एते सर्वेपि विषयाः विवेचिताः सन्ति। तस्यैव एकम् उदाहरणं ददामि। प्रारम्भे एव चाणक्यः यः अस्ति नायकः, सः एकं कूटलेखं लेखयति। तर्हि कूटलेखनानन्तरं सः मनसि चिन्तयति, अनेन खलु लेखेन राक्षसो जेतव्यः। राक्षसः अस्ति अपरपक्षस्य अमात्यः। सः कथं चन्द्रगुप्तस्य अमात्यरूपेण भवेत्, एतदर्थमेव मुद्राराक्षसनाटकस्य रचना कृता अस्ति। तर्हि सः चिन्तयति, अनेन खलु लेखेन राक्षसो जेतव्यः इति सः मनसि चिन्तयति। तस्मिन्नेव समये प्रतिहारी आगत्य कथयति, जयतु जयतु आर्य। तर्हि नाटकेषु एतादृशी व्यवस्था तत्र व्यवस्था भवति यत् कोऽपि गच्छति तर्हि तस्य
आदरं करोति, अतएव आदरार्थम ऐसा प्रतिहारी कथयति जयतु जयतु आर्य। स चिन्तयति अनेन खलु लेखेन राक्षसो जेतव्य, तस्मिन्नेव समये आगत्य ऐसा कथयति जयतु जयतु आर्य। तर्हि अनेन प्रकारेण उक्ति भिन्ना, परन्तु अन्य उक्ति तत्र आगत्य पताकावत् तत् कार्यं साधयति, अग्रे गत्वा चाणक्यस्य जयः भवति। अतएव अत्र पताका स्थानकम्। तर्हि पताका स्थानके किं भवति? यत् वाक्यं किमपि अस्ति, परन्तु तस्य अभिप्रायः यः आगच्छति सः अभिप्रायः अग्रे गत्वा सत्यं भवति। तर्हि इदं भवति अन्योक्तिसूचना। तस्यैव विवेचनम् एषः धनञ्जयः कृतवान् अस्ति। तस्य भेदद्वयं भवति इति तेन उक्तमस्ति। एकत्र सः कथयति यत् किमपि वस्तु अस्ति, कथनमस्ति, तर्हि प्रस्तुते कथने अप्रस्तुतस्य कल्पना जायते। तर्हि तत्र यद् वाक्यम् आगच्छति तेनैव वाक्येन द्वितीयस्य अर्थस्य प्रतीतिः जायते। द्वितीय पताका स्थानके किं भवति? तस्मिन् वाक्ये विशेषणं यदागच्छति तस्य विशेषणेनैव अन्यः अर्थः यः अग्रे आगमिष्यति तस्य बोधः जायते। इत्थं भेदद्वयं तेन धनञ्जयेन कृतमस्ति। वस्तुतः भरतमुनिः पताका स्थानकस्य भेदचतुष्टयं कृतवान् अस्ति। साहित्य दर्पणकारः विश्वनाथः अपि भेदचतुष्टयं कृतवान् अस्ति। अन्येपि अनेके नाट्यशास्त्रकाराः पताका स्थानकस्य चातुर्विध्यं प्रतिपादयन्ति, परन्तु अत्र एषः भेदद्वयं करोति। भेदद्वयस्य उदाहरणम् अत्र दत्तमस्ति, तत्र अहं सम्यक् न ज्ञापयिष्यामि, केवलम् एतावदेव भवन्तः स्वीकुर्वन्तु यत् कथ्यते किमपि तस्य भावः तस्मिन् समये अस्ति, सः भवति, परन्तु तस्य अर्थः भिन्नः भूत्वा पुनः अग्रे आगच्छति, तर्हि एतादृशं वाक्यं यद् भवति तत्र पताका स्थानकं भवति। एतस्मिन् विषये साहित्यदर्पणे उक्तमस्ति। तत्र अस्ति यत्रार्थे चिन्तिते न्यस्मिन् तल्लिङ्गोऽन्यः प्रयुज्यते आगन्तुकेन भावेन पताका स्थानकम्। तर्हि आगन्तुकेन भावेन आगन्तुकः अर्थः यः आगच्छति सः अर्थः अपि स्वीकार्यः अस्ति, तदा तत्र पताका स्थानकं भवति। तत्रैव मुद्रणाक्षसे एव तस्मिन्नेव समये सः चिन्तयति यत् मया राक्षसः गृहीतव्यः। तस्मिन् समये एकः शिष्यः अस्ति, सः कथयति गृहीतः आर्य, अर्थात् सः कथयति यत् भवता यः निर्देशः दत्तः अस्ति सः मया गृहीतः, परन्तु चाणक्यः मनसि कथयति यत् अनेन प्रकारेण राक्षसः गृहीतः भविष्यति। तर्हि इत्थं तत्र गृहीतः आर्यः इति कथने पुनः पताका स्थानकम् अस्ति। तर्हि पताका स्थानके इत्थमेव भवति।
तथैव अन्य एकः गण्डः अपि विषयः भवति। त्यजतु बहवः सन्ति विषयाः, विस्तृतं नाट्यशास्त्रम् अस्ति। तत्र विविधाः विषयाः विवेचिताः सन्ति। सर्वेषां विषयाणां विवेचनं कथं भविष्यति, यतोहि दशरूपकं तु प्रकरणग्रन्थः अस्ति। प्रकरणग्रन्थे किं भवति, किमपि एकम् अंशं स्वीकृत्य तस्यैव विवेचनं केवलं भवति। अतएव दशरूपकानुसारमेव अहं विषयं स्थापयामि। इत्थं पताकास्थानकं तत्र धनञ्जयेन प्रतिपादितमस्ति। वस्तुतः पताकास्थानकस्य समयः नासीत्, परन्तु सः उक्तवान् यत् पताका इति शब्दः आगतः, अतएव अहं पताकास्थानकमपि प्रतिपादयामि। वस्तुतः अस्ति किं, पताका पुनश्च प्रकट द्वयोः विवेचनम् अग्रे अपि आगमिष्यति भिन्नरूपेण, परन्तु प्रारम्भे एव कथावस्तुनः द्वैविध्यं प्रतिपादितमस्ति, आधिकारिकं प्रासङ्गिकं च। तर्हि आधिकारिकी कथा मुख्या कथा, प्रासङ्गिकी कथा या भवति सा प्रसङ्गतः प्राप्ता कथा भवति। सापि विविधा भवति, या बहुदूरकालपर्यन्तं गच्छति मुख्यया कथया सह, सा कथा पताका भवति। या कथा किञ्चित् कालपर्यन्तम् आगत्य मुख्यां कथां संवर्धयति, सा कथा प्रकटी भवति। इत्थं प्रासङ्गिकी या कथा भवति, वस्तु भवति, तस्याः भेदद्वयं जायते, पताका प्रकटी च। अतएव पताका प्रकटी इत्यनयोः नाम अत्र आगतम्। यद्यपि पताका प्रकटी इत्यनयोः नाम अग्रे आगमिष्यति, तस्य द्वयोः विवेचनम् अग्रे अस्ति मुख्यरूपेण। तथैव पताका आगतं, पताका शब्दः आगतः, अतएव पताका स्थानक शब्दस्य विवेचनम् एषः कृतवान् अस्ति। अस्तु, एषा स्थितिः अस्ति। अस्तु, अग्रे भवामः। पताका स्थानकम् अभवत्, तस्य उदाहरणद्वयम् अस्ति, अहं त्यजामि, अन्यथा तस्य उदाहरणस्य विवेचने बहु समयः गमिष्यति। भवन्तः सर्वे स्वयमेव पठन्तु। अधुना अग्रे अस्ति, प्रख्यातोत्पाद्य मिश्रत्व भेदात् त्रेधा तत्त्रिधा। प्रख्यात उत्पाद्य मिश्रम इति भेदात् त्रेधापि तत्त्रिधा। मिश्र इत्यस्य कल्पना धनञ्जयस्य अस्ति। तेन मिश्र कथायाः विवेचनं न कृतमस्ति, परन्तु एषा कल्पना सम्यक् एव प्रतीयते यत् इतिहासादिषु यस्य प्रसिद्धिः अस्ति, सा कथा प्रख्यात कथा, कविकल्पिता कथा, उत्पाद्य कथा। परन्तु यत्र द्वयोः मेलनम् अस्ति, सा कथा मिश्रकथा भविष्यति। तर्हि एषः विषयः तस्य अस्ति, कार्यः एव अस्ति, परन्तु प्रायः अन्ये ये नाट्यशास्त्रकाराः सन्ति, ते मिश्रकथा इत्यस्य उल्लेखं न कृतवन्तः सन्ति। सः भरतमुनिः तु न कृतवान् एव अस्ति। एषः विश्वनाथ महापात्रः साहित्यदर्पणे अपि अस्य विवेचनं न कृतवान् अस्ति। भोजराजः न कृतवान्। इत्थं बहवः न कृतवन्तः सन्ति, परन्तु अत्र मिश्रकथा, मिश्रवस्तु इत्यस्य विवेचनम् अस्ति। अस्तु, तर्हि वस्तुतः त्रैविध्यं, प्रख्यातम्, उत्पाद्यं, मिश्रं च। अधुना आधिकारिकी कथा
प्रासंगिकी कथायां पताका कथा प्रकरी कथा च तर्हि कथा वस्तुनः त्रैविध्यम् अभवत् आधिकारिकी पताका प्रकरी च पुनः एतेषां यदि विवेचनं वयं कुर्मः तदा आधिकारिकी कथा अपि प्रख्याता भविष्यति उत्पाद्या भविष्यति मिश्रा च भविष्यति पुनः पताका कथा अपि तथैव भविष्यति पुनः प्रकरी कथा अपि तथैव भविष्यति इत्थं यदि वयं गणनां कुर्मः तदा अनन्ताः कथाः इत्थं भविष्यन्ति एतस्मिन् विषये एव धनञ्जय अत्र कथयति प्रख्यातोत्पाद्य मिश्रत्वात् भेदात् त्रेधापि तत्त्वया त्रेधा अपि त्रिधा आधिकारिकी कथा पताका कथा प्रासंगिकी कथा त्रेधा त्रिविधत्वं प्रख्यातम् उत्पाद्यं मिश्रम् इति रूपेण त्रेधा अपि त्रिधा त्रिविधा तर्हि प्रख्यातम् इतिहासादेः उत्पाद्यं कविकल्पितम् प्रख्यातं किं भवति इतिहासादेः इतिहासादिषु यस्य प्रसिद्धिः अस्ति तत् वस्तु प्रख्यातम् पुनश्च उत्पाद्यं कविकल्पितम् नाटककारैः कल्पितम् अथवा कविभिः यत् कल्पितं भवति तद् वस्तु उत्पाद्यम् अधुना अस्ति मिश्रं च संकरान्नान्तो दिव्यमर्त्यादिभेदः अधुना मिश्रं किं भवति मिश्रं च संकरान्नान्तो मिश्रं च संकरं संकर इति शब्दः दन्त्यस्व अस्ति शंकर तालव्यश इत्यस्य शिव परन्तु संकर इति यत्र द्वयोः मेलनं क्रियते तेन कस्यापि उत्पत्ति भवति सा उत्पत्ति संकर रूपेण कथ्यते हिंदी भाषायां सामान्य रूपेण यदि वयं कथयामः गाली रूपेण भविष्यति परन्तु दोगलाई संकर अर्थात द्वयोः मेलनेन किमपि तृतीयम् आगच्छति तत् संकरं कथ्यते तर्हि मिश्रे किं भवति प्रख्यातम् उत्पाद्यं द्वयोः मेलनं भवति तर्हि मिश्रं च संकरं संकरान्नान्तो दिव्यमर्त्यादिभेदः अनंत रूपेण दिव्यमर्त्य इत्यादि रूपेण तस्य भेदः भविष्यति एताः याः कथाः सन्ति ताः कथाः यथा चिन्तयतु आधिकारिकी कथा एव आधिकारिकी कथा दिव्यं भविष्यति मर्त्यं भविष्यति दिव्या दिव्यं वा भविष्यति दिव्यं देवतादयः यत्र पात्राणि भवन्ति अथवा मर्त्यं भविष्यति मर्त्यलोकवासिनः तस्य नायकाः भविष्यन्ति अथवा दिव्या दिव्यं यक्षरक्षस गन्धर्वादयः ये सन्ति ते दिव्या अपि सन्ति मर्त्याः अपि द्वयोः मध्ये भवन्ति तर्हि तं दिव्यम् अदिव्यम् अर्थात् दिव्यं मर्त्यं पुनश्च दिव्या दिव्यम् अनेन प्रकारेण यदि सर्वेषां विवेचनं यदि वयं कुर्मः तर्हि आधिकारिकी कथा पताका कथा प्रकरी कथा पुनश्च प्रख्यातम् उत्पाद्यं मिश्रं तर्हि सर्वत्रापि यदि वयं मेलनं कुर्मः सर्वत्र योजयामः दिव्यं मर्त्यं दिव्या दिव्यं च तर्हि चिन्तयन्तु
कति भेदाः भवितुमर्हन्ति अतएव अनन्ताः भेदाः एतेषां भविष्यति इति धनञ्जयः प्रतिपादयति। अधुना अन्यः विषयः तस्येतिवृत्तस्य किं फलम् इत्याह। इतिवृत्तस्य अर्थात् कथावस्तुना फलं किं भवति एतस्मिन् विषये अत्र उक्तमस्ति कार्यं त्रिवर्गस्तच्छुद्धम् एकानेकानुबन्धि च। आचार्यः धनञ्जयः कथयति यत् इतिवृत्तस्य फलं भवति कार्यम् इति। कार्यं कीदृशं भवति त्रिवर्गस्य प्रतिपादनं करोति। त्रिवर्गः किं धर्म अर्थ काम। तर्हि त्रिवर्ग प्रतिपादनं नाटके भवति। नाटकादिभ्यः त्रिवर्गस्य प्राप्तिः जायते। यद्यपि ऐसा कथयति यत् त्रिवर्गस्य प्राप्तिः भवति परन्तु अनेके तु कथितवन्तः सन्ति धर्मार्थ काम मोक्षाणां वैचक्षणीयं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यसेवनम्। चतुर्वर्ग फल प्राप्ति सुखादल्पतयामपि काव्यादेव यतस्तेन इत्थं चतुर्वर्गस्य प्राप्ति विषये शास्त्रकाराः उक्तवन्तः सन्ति परन्तु धनञ्जयः कथयति यत् न केवलं नाटकैः त्रिवर्गस्य प्राप्तिः भवति धर्मार्थ कामानामेव प्राप्तिः भवति। अतएव अग्रे गत्वा एषः एकः विषयः आगतः आसीत् यत् अष्टौ एव रसाः भवन्ति परन्तु शान्तोऽपि नवमो रसः इत्युक्त्वा शान्तरसस्य नवमरसत्वं प्रतिपादितमस्ति परन्तु मुख्ये प्रतिपाद्ये अष्ट एव रसाः उल्लिखिताः सन्ति। शान्तोऽपि नवमो रसः इति उक्त्वा नवम रसस्य प्रतिपादनं भिन्नतया क्रियते। अतः अनेके शास्त्रकाराः इत्थं कथयन्ति यत् शान्तरसः रसः अस्ति स्वीकार्यः अस्ति परन्तु नाटकेषु स्वीकार्यः नास्ति। अरे शान्तरसस्य प्रतिपादनं कथं भविष्यति शमः भवति अथवा निर्वेदः भवति निर्वेदस्य प्रतिपादनं कथं भविष्यति निर्वेदः स्थायी भावः तस्य अस्ति अथवा शमः अपि अस्ति द्वयोः मध्ये विवेचनम् अस्ति। तर्हि यत्र निर्वेदः भविष्यति तस्य रङ्गमञ्चीकरणं कथं भविष्यति। अतएव शान्तरसः नाट्येषु न भवेत् इति एषः विषयः विस्तरेण विवेचितः अस्ति। पप्पुकुमारस्य यः गुरुः अस्ति ताराकान्त शुक्ल महोदयः तस्य तस्मिन् एव विषये शोधकार्यम् अस्ति अतएव विस्तरेण तस्मिन् विषये अहं नाहं कथयामि परन्तु एषः विषयः आगतः अस्ति अतएव केवलम् उल्लेखं करोमि यत् शांत रसः नाटकेषु भवेत् न वा एषः धनञ्जयः न स्वीकरोति। साक्षात् उक्तवान् अस्ति त्रिवर्गस्य साधनं भवति परन्तु ममापि डीलिट् इत्यस्य शोधकार्यम् अस्ति तत्र तु मया केवलं तादृशानामेव नाटकानां चयः कृतः अस्ति ये शान्तरसादिकस्य मुख्यत्वेन विवेचनं कुर्वन्ति।
अग्रे गत्वा नाट्यशास्त्रकाराः स्वीकृतवन्तः सन्ति यत् मोक्षस्यापि विवेचनं नाटकद्वारा नाट्यद्वारा भवितुमर्हति इति। परन्तु अत्र किमस्ति यत् कार्यं त्रिवर्गः, फलं त्रिवर्गस्य प्राप्ति, धर्मार्थ कामानां प्राप्ति एव फलमिति। पुनः तत् कीदृशं भवति? शुद्धम् एकम् अनेकानुबन्धी च। शुद्धम अर्थात एक, शुद्ध रूप से एक, शुद्ध रूपेण धर्मस्यैव प्रतिपादनं, शुद्ध रूपेण अर्थस्यैव प्रतिपादनं, शुद्ध रूपेण कामस्यैव केवलं प्रतिपादनम् इति। तर्हि शुद्धम अर्थात केवलम् एकम्। अथवा द्वयोः प्रतिपादनम् अर्थात धर्मस्य अर्थस्य च प्रतिपादनम्, अथवा त्रयानुबन्धी भवितुमर्हति, त्रयाणां प्रतिपादनं तत्र भवेत्, अर्थात धर्मार्थ कामानां प्रतिपादनं भवेत्। इत्थम् अनेन प्रकारेण नाटकै फलस्य प्राप्तिः या भवति सा प्राप्तिः केवलं धर्मस्यापि तेन प्राप्तिः भविष्यति, केवलम् अर्थस्य प्राप्तिः भविष्यति, अथवा केवलं कामस्य प्राप्तिः भविष्यति, अथवा धर्मार्थयोः प्राप्तिः भविष्यति, अर्थकामयोः प्राप्तिः भविष्यति, धर्मार्थ कामानां प्राप्तिः भविष्यति। अनेन प्रकारेण भिन्न भिन्न रूपेण प्राप्तिः भवितुमर्हति इति धनञ्जयः कथयति। कार्यम् इत्यत्र एतत् इदमेव कथयति, परन्तु अस्य विवेचनं बहु सम्यक् अस्ति न वा इति वक्तुं न शक्यते। एतस्मिन् विषये अग्रे अहं पुनः किञ्चित् कथयिष्यामि। अत एव अधुना एतावदेव कथयामि यत् एषः कार्यम् इति फलं स्वीकरोति। वस्तुतः कार्यम् इत्यत्र भरतमुनिः समारम्भं स्वीकरोति। आरंभ कार्यस्य आरंभः इति, परन्तु एषः कार्यम् अर्थात फलमेव स्वीकरोति। तर्हि काठिन्यं जायते, त्वरितमेव विवेचनम् आगच्छति, सः एव विषयः अग्रे आगच्छति। अतएव अधुना त्यजामि, यतोहि अग्रे अस्य विवेचनमस्ति। तर्हि इत्थं कार्यं त्रिवर्गस्तच्छुद्धम् एकानेकानुबन्धी च। अधुना तस्य कथं साधनं भवेत्? साध्यम् इदमस्ति, त्रिवर्गप्राप्तिः नाट्यस्य साध्यम्। तर्हि साधनं, तर्हि एतस्मिन् विषये कथि उक्तमस्ति, स्वल्पोद्दिष्टस्तु तद्धेतुर्बीजं विस्तार्य नेकधा। यत् नाट्यवस्तु भवति तन्नाट्यवस्तु पूर्वं बीज रूपेण आगच्छति, तस्यैव विस्तारः अग्रे गत्वा भवति। चिन्तयतु, वटवृक्षः अस्ति, वटवृक्षस्य फलं भवति लघुरूपेण, परन्तु तत्रापि बीजाः अनेकाः भवन्ति। शतशः बीजाः एकस्मिन्नेव फले भवन्ति। सः अतीव लघु बीजः वटस्य रूपं स्वीकरोति। तथैव बीजवत् या कथा भवति सा एव कथा विस्तार्य अनेकधा जायते, तस्यैव विस्तारः अग्रे गत्वा
आगच्छति तर्हि नाटकेषु बीजवत् कथावस्तुनः प्रतिपादनं भवति, सा कथा वृद्धिं प्राप्य विस्तृततां प्राप्ति। तर्हि स्वल्पोद्दिष्टस्तु, स्वल्परूपेण उद्दिष्ट उद्देशः इति एकः शब्दः अस्ति, उद्देश्यम् इति एकः शब्दः अस्ति। उद्देशः कोऽपि कथयिष्यति उद्देशः इत्यस्य कः अर्थः? न न ऐसा कथयति यत् अहम् उक्तवान् अस्मि। उद्देशः उद्देश्यं द्वयोः मध्ये कः भेदः? भारती जी भवान् भवती कथयतु। मौनमेव प्रतिपादयति यत् न कथयिष्यति। उद्देशः अर्थात् नामग्रहणम्। उद्देशः अर्थात् नामग्रहणम्। औद्देश्यम्, उद्देश्यं तु भवन्तः जानन्ति, अनेन उद्देश्येन अहमिदं कार्यं करोमि, उद्देश्यमस्ति। परन्तु उद्देशः अर्थात् नामग्रहणम्। तर्हि उद्दिष्टमस्ति अर्थात् तद्विषये उक्तमस्ति, तद्विषये नामग्रहणं कृतमस्ति। अत्र उद्दिष्ट शब्दः अस्ति। स्वल्पोद्दिष्टस्तु तद्धेतु, तस्य हेतु स्वल्पतया उद्दिष्टः अस्ति। उद्दिष्टः अस्ति अर्थात् वर्णितः अस्ति। बीजं विस्तार्यते कदा, बीजमेव अनेक रूपेण विस्तृतं भूत्वा अस्माकं सम्मुखम् आगच्छति। वस्तुतः अत्र धनञ्जयः बीजस्यापि उल्लेखं कृतवान् अस्ति, परन्तु एषः विषयः अपि तु अग्रे एव आगमिष्यति। भवतु नाम यथा अत्र प्रतिपादितमस्ति तथैव अहं कथयामि। अग्रे अस्ति अवान्तरार्थ विच्छेदे बिन्दुः अच्छेद कारणम्। बीज आगच्छति, परन्तु बीजे आगते कथावस्तु आगता, कथावस्तुना बीजवपनं जातम्, परन्तु तत्र बीजवपने मध्ये विच्छिन्नता आगच्छति यदा, तदा बिन्दुरूपेण सा कथा पुनः योजिता भवति। अतएव बिन्दुः अच्छेद कारणं, पुनः तस्य योजनस्य कार्यं बिन्दुः करोति। इत्थं बीज बिन्दुः, बीजं बिन्दुः च बीजं। तर्हि अनेन प्रकारेण बीजस्य उल्लेखः अभवत्, बिन्दोः उल्लेखः अभवत्। अधुना बीज बिन्दुद्वयस्य विवेचनं कृत्वा धनञ्जयः अग्रे कथयति यत् बीजबिन्दुपताकाख्य प्रकरीकार्यलक्षणा अर्थप्रकृतयः पञ्च तायेताः परिकीर्तिताः। अनेन विचितम् अस्ति, पूर्वं किं भवति, बीजं किं भवति, बीजं भविष्यति अथवा बीजः भविष्यति, बीजः एव भवति। तर्हि पुनः बिन्दु द्वयोः विवेचनं कृत्वा तदनन्तरं कथयति यत् बीज बिन्दु पताका प्रकरी कार्यरूपेण पञ्च अर्थप्रत्ययः भवन्ति। सर्वेषां तत्त्वानां विवेचनं कृत्वा पताका प्रकर्योः विवेचनं पूर्वं कृतं,
कथा वस्तुना प्रासंगिक कथा वस्तु इत्यस्य विवेचन क्रमे पुनश्च बीजस्य उल्लेखः अभवत् नहीं कार्यस्य उल्लेखः अभवत् कार्यं किं तर्हि धनञ्जयानुसारं फलमस्ति पुनः तदनन्तरं बीजस्य उल्लेखः अभवत् बिन्दोः उल्लेखः अभवत् इत्थं पताका प्रकरी कार्यं बीजः बिन्दुः अग्रे गत्वा एषः कथयति यत् बीज बिंदु पताकाख्य प्रकरी कार्य लक्षणा एते अर्थ प्रकृतया भवन्ति अर्थ प्रकृतया के भवन्ति प्रयोजन सिद्धि हेतवः भवन्ति अर्थ प्रकृतया अर्थ प्रकृतीनां विवेचनं नाट्यशास्त्रस्य महत्वपूर्णं विवेचनम् अस्ति अर्थ प्रकृतया अर्थात प्रयोजन सिद्धि हेतवः प्रयोजनस्य सिद्धिं कुर्वन्ति अत्र पूर्वं प्रयोजनम् उक्तमस्ति प्रयोजनं किं भवति प्रयोजनम् अर्थात् फलं फलं किम् अस्ति कार्यं तर्हि कार्यं फलम् अर्थात् तस्य प्राप्ति एव फलं फलम् अर्थात् साध्यम् अत्र कथयन्ति एते यत् बीज बिंदु पताका प्रकरी कार्य लक्षणा अर्थ प्रकृतया के भवन्ति तर्हि अर्थ प्रकृतयः सन्ति प्रयोजन सिद्धि हेतवः भवन्ति प्रयोजनस्य सिद्ध्यर्थं हेतुभूता साधनभूता पूर्वं कार्यं साध्यम् उक्तमस्ति अत्र उच्यते यत् साधनभूतं तर्हि कार्यं साध्यम् अस्ति अथवा साधनम् अस्ति एषः एव प्रश्नः अतएव धनञ्जयस्य विवेचनम् अत्र प्रश्नचिह्नम् उत्पादयति अतएव भरतमुनिना कार्यविषये भिन्नतया विवेचनं कृतमस्ति परन्तु अत्र यत् विवेचनमस्ति तस्मिन् विवेचने प्रश्नः तु आगच्छति यत् पूर्वं भवता उक्तमस्ति यत् कार्यं फलमस्ति फलम् अर्थात् साध्यमस्ति अधुना साधन रूपेण पुनः कथयति यत् पंच साधनानि भवन्ति पंच अर्थ प्रकृतयः प्रयोजन सिद्धि हेतवः भवन्ति प्रयोजनस्य सिद्ध्यर्थं हेतुभूता कारणभूता हेतु साधनभूता भवन्ति तर्हि कार्यं साध्यम् अपि कार्यं साधनम् अपि अतएव अत्र प्रश्नः अस्ति अतएव तत्र भरतमुनिना उक्तमस्ति यत् कार्यं यत् अस्ति प्रारम्भे स तत्र कार्य इत्यस्य अभिप्रायः आरम्भः समारम्भः इति सः विषयः अस्ति विवेच्य अस्ति एकस्मिन् विषये भवन्तः सर्वे प्रायः सर्वे अत्र ये सन्ति ते छात्राः तु न सन्ति सर्वे प्रबुद्धाः सन्ति तेषां उपरि एषः प्रश्नः आगतः यत् एतस्मिन् विषये भवन्तः विचारं कुर्वन्तु अस्तु एकां अन्यां वार्तां कथयितुम् इच्छामि यथा योगसूत्रे अस्माभिः दृष्टमासीत् योगदर्शने अष्टांग योगस्य विवेचनम् आसीत्
यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधय तरी एतानि अष्टांगानि योग प्राप्तौ साधन भूतानि। योग अर्थात समाधि अस्य विवेचनम् अहं कृतवान् आसम् तस्मिन् समये। तर्हि साध्यमस्ति समाधि। अष्टांगी योगेषु अष्टमम् अंगम यदस्ति तत् समाधि अस्ति। तर्हि समाधि साधनम्। तथैव यथा तत्र प्रश्नः आगतः आसीत् यत् समाधि साध्यं समाधि साधनं तर्हि कथं भविष्यति। तर्हि तत्र अहम् उक्तवान् आसम् यत् अष्टांगेषु समाधि इत्यस्य यः उल्लेखः अस्ति तत्र समाधि अर्थात् समाहित चित्तता। समाधि अर्थात् योगः न। तथैव अत्रापि विवेचनं करणीयं भविष्यति यत् पूर्वं कार्यम् अर्थात् सामान्य रूपेण यत् कार्यं भवति तत् कार्यम् अर्थात् आरम्भं कृत्वा तस्य अग्रे प्रतिफलनम् इति भवेत्। इत्थं कार्यं भवेत्। कार्यस्य अर्थः तर्हि भगवद्गीता यथा कथयति स एव विषयः तत्र कार्यं भविष्यति। धनञ्जयस्य प्रश्नः जायते। अस्तु तर्हि अत्र यः मुख्यः प्रतिपाद्यः विषयः अस्ति कथावस्तुनः विषये सः विषयः अत्र आगतः। अत्र अस्ति किं यत् अर्थप्रकृतया पञ्च सन्ति। अर्थप्रकृतया अर्थात् प्रयोजन सिद्धि हेतव प्रयोजनस्य सिद्ध्यर्थं ये कारणभूता भवन्ति ते। तर्हि प्रयोजन सिद्धि हेतवः अर्थप्रकृतया पञ्च। बिन्दु पताका अग्रे आगच्छति तथा अस्मिन् भविष्ये अग्रे पश्चात् अवस्था पञ्च आरम्भ नियतानि फलानि। ये आरम्भ कार्यस्य आरम्भति यस्य कृते दोलायमानता स्थितिः आगच्छति यत् प्राप्तिः भविष्यति न वा भविष्यति तदा सा तृतीया स्थितिः भवति प्राप्त्याशायाः। पुनः चतुर्थी स्थितिः भवति नियतावृत्तिः। अधुना सर्वं कार्यं सुसम्बद्धमस्ति। अधुना फलस्य प्राप्तिः भविष्यति तर्हि नियतावृत्तिः निश्चितम् आपत्तिः निश्चिता। अधुना फलं निश्चयेन प्राप्तं भविष्यति इति एषा चतुर्थी स्थितिः भवति। अन्ते गत्वा किं भवति फलागमः फलस्य प्राप्तिः जायते। तर्हि इत्थं पञ्च अवस्थाः भवन्ति आरम्भः यत्नः प्राप्त्याशा नियतावृत्तिः फलागमः। अपरत्र बीज बिन्दु
पताका प्रकरी कार्यं च पंचार्थ प्रकृत्या। धनंजय कथयति यत् एकैकस्य मेलनेन पंचसन्धीनां विवेचनं जायते। पंचसन्धि विवेचनमेव महत्वपूर्णं विषयः भवति नाट्यशास्त्रस्य कथावस्तूनां कृते। तर्हि पंचसन्धयः भवन्ति। पंचसन्धीनां निर्माणे एते पंच अर्थ प्रकृतयः एताः पंच अर्थ प्रकृतयः एताः पंच अवस्था च मिलित्वा एकैकस्य सन्धेः निर्माणं कुर्वन्ति इति धनञ्जयः कथयति। ते पंच सन्धयः सन्ति। मुखं, प्रतिमुखं, गर्भः, विमर्शः, निर्वहनं च। विस्तरेण विवेचनं भविष्यति अग्रे। तर्हि मुखं, प्रतिमुखं, गर्भः, विमर्शः, निर्वहनं च। अर्थात् एकम् एकं योजयतु। प्रथमा अर्थ प्रकृति अस्ति बीजं। प्रथमा अवस्था अस्ति आरंभ। तर्हि बीज अर्थ प्रकृत्या सह आरंभावस्थाया मेलनेन मुख संधे निर्माणं भवति। तथैव बिंदु अर्थ प्रकृतिना सह यत्नावस्थाया मेलनेन प्रतिमुख संधे निर्माणं भविष्यति। तथैव पताका अर्थ प्रकृत्या सह प्राप्त्यासा अवस्थाया मेलनेन गर्भसन्धे निर्माणं भविष्यति। इत्थमेव प्रकरी अर्थ प्रकृत्या सह नियताप्त्याः अवस्थायाः मेलनेन विमर्श संधे निर्माणं भविष्यति। अन्ते च कार्य अर्थ प्रकृत्या सह फलागमावस्थाया सह मेलनेन निर्वहन संधे निर्माणं भविष्यति इति धनञ्जयः प्रतिपादयति। असीव विवेचनम् अग्रे भविष्यति। भवतु अद्य केवलं एतावत् उक्त्वा मंगलाचरणं भवतु प्रश्नः कोऽपि? पप्पू कुमार सर्वं श्रुतम् आसीत् सम्यक् रूपेण? आं महोदय श्रुतम्। अन्ते किञ्चित् काले काठिन्यम् आसीत्, पुनः सम्यक् अभवत्। अच्छा, चित्रम् आगच्छति स्म? आं महोदय सम्यक् आगच्छति इदानीं। यतोहि एकपक्षतः अहं वदामि, अत एव मध्ये मध्ये मनसि जायते यत् भवन्तः सर्वे शृण्वन्ति अथवा न शृण्वन्ति, कस्यापि मुखं तु अहं पश्यामि न। अत एव मनसि एषः भावः आगच्छति, अत एव पृष्टवान्। भवतु अद्य यदि कोऽपि प्रश्नः स्यात्। 5 निमेषाः अवशिष्टाः सन्ति। वस्तुतः कथा वस्तुनः विवेचने निर्माणमेव यदि पंचसन्धिः निर्माणं भवति
एषः विषयः आगतः, तस्य केवलम् उल्लेखम् अहं कृतवान् अस्मि। अग्रे तस्य भवति तथा उद्देश्यः इत्यस्य अन्वेषणमपि अर्थः भवति किम्? नहीं उद्देश्य अर्थात नामग्रहण, उद्देश्य अर्थात अहं कुत्रापि पठितवान् अन्वेषणम् इति अपि तत्र प्रायः अन्वेषणं तु भविष्यति, अन्वेषणम् उद्देश्य अभिधान उद्देश्य अभिधानम् अभिधानमपि अन्वेषणमपि लिखितमासीत् तत्र स्यात् कदाचित्। इति भविष्यति। अन्वेषणं कथं भविष्यति? अन्वेषणं तु न स्वीकरोमि यत् अन्वेषणम् इति अभिधानमपि लिखितम् आसीत् अस्त्येव, संज्ञापि अस्ति, नामकरणमपि भविष्यति, नामधेयमपि भविष्यति, परन्तु अन्वेषणं भविष्यति। भिन्नः अर्थः प्रतिपादयति। एते लघु लघु शब्दाः सन्ति, परन्तु एतस्मिन् विषये वयं विचारं न कुर्मः। अधुना पर्यन्तं मनसि आगच्छति स्म उद्देश्यम् उद्देशः, परन्तु द्वयोः मध्ये भेदः अस्ति न वा इति तु अस्तु। अन्यः कोऽपि? यदि नास्ति कोऽपि तर्हि महोदय, अहं पप्पु अस्मि महोदय। अहं प्रथमं द्वितीयदिने भवद्भिः एका वार्ता उक्ता आसीत् नाट्यनृत्ययोः विषये। नाट्यं तदा अहं प्रष्टुमिष्टवान्, किन्तु समयः न आसीत्। आं, नाट्यं वाक्यार्थाभिनयः, पुनः नृत्यं पदार्थाभिनयः। तर्हि नृत्यं कथं पदार्थाभिनयः, और नाट्यं पुनरपि कथं वाक्यार्थाभिनयः? नाट्ये तु वाक्यं भवति तु, आम्, परन्तु नृत्ये वाक्यं न भवति। तस्य तु कस्यापि पदार्थस्य केवलं तस्य नृत्यरूपेण प्रस्तुतिः भवति, परन्तु नाट्ये किं भवति, वाक्यार्थस्य विवेचनं भवति। वाक्येन सह अर्थ आगत्य विषयं स्थापयति। अतएव अहं न कथयामि इति तु महर्षिणा भरतः कथयति यत् तत्र वाक्यार्थस्य अभिनयः भवति, अत्र पदार्थस्य अभिनयः भवति। महोदय, अस्मिन् विषये मम एकं चिन्तनं मम मनसि आगच्छति यत् नृत्ये तु यः नृत्यं करोति या नृत्यं करोति सा नर्तकी वा यः तालः भवति, तालानुसारमेव अङ्गसञ्चालनं करोति। अतः तालः पदार्थः एव अस्ति वा तालः पदार्थः अस्ति, पदार्थानुसारम् एव इति कथ्यते? नहीं, वाक्यार्थः तु नास्ति, न, वाक्यार्थः नास्ति। अतएव नाट्ये वाक्यार्थाभिनयः भवति, अत्र पदार्थाभिनयः अस्ति इति नाट्यशास्त्रकाराः स्वीकुर्वन्ति। तर्हि महोदय, नृत्यकारणे यत् नृत्यं कथितमस्ति पदार्थानुभवः पदार्थाभिनयः, तर्हि अत्र तालानुसारमेव, तालकारणात् एव पदार्थाभिनयः अस्ति वक्तुं शक्यते। एतस्मिन् विषये विस्तरेण अहमपि नाहं कथयिष्यामि, यतोहि नृत्यविषये मम ज्ञानं तथा नास्ति। अस्तु तु भिन्नं तत्त्वमस्ति। नृत्यदृष्ट्या अनेके ग्रन्थाः मत्पार्श्वे अपि सन्ति, परन्तु कदापि अहं प्रयत्नं न कृतवान् यत् तस्मिन् विषये ज्ञानं भवेत्। कथं किं विषयम् अहं जानीयामि।
आं महोदय, भवतु। आं महोदय। इदानीं शान्तिमन्त्रः भवेत् महोदय। धनञ्जय पाण्डे शास्त्री महोदयः। आमामाम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। श्री गुरुभ्यो नमः। सर्वेभ्यो नमो नमः। शुभ संध्या। नमः। महोदय नमो नमो नमः। नमः महोदय। हाँ, सर्वेभ्यः नमः। श्वः मेलनं भविष्यति। स्वागतम्।